सुदर्शन षट्कं प्रारम्भम्। सहस्रादित्यसङ्कासं सहस्रवदनं परं सहस्रदोःसहस्रारं प्रपद्येऽहं सुदर्शनं। हसन्तं हारकेयूरमकुटाङ्गदभूषणैः शोभनैर्भूषिततनुं प्रपद्येऽहं सुदर्शनं। स्राकारसहितं मन्त्रं वदनं शत्रुनिग्रहं सर्वरोगप्रशमनं प्रपद्येऽहं सुदर्शनम्। रणत्किङ्किणिजालेन राक्षसघ्नं महाद्भुतं व्युप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं। हूङ्कारभैरवं भीमं प्रणातार्तिहरं प्रभुं सर्वपापप्रशमनं प्रपद्येऽहं सुदर्शनम्। फट्कारास्तमनिर्देश्य दिव्यमन्त्रेण संयुतं शिवं प्रसन्नवदनं प्रपद्येऽहं सुदर्शनम्। एतैः षड्भिः स्तुतो देवः प्रसन्नः श्रीसुदर्शनः रक्षां करोति सर्वात्मा विजयी भवेत्।